जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्री रामचंद्र परब्रह्मणे नमः। सर्गः 30 श्लोका नंबर 1। अथ 30 सर्गः। हनुमानपि विक्रान्तः सर्वं शुश्राव तद्वतः सीतायास्त्रिजटायाश्च राक्षसीनां च तर्जितम् अवेक्षमानस्तां देवीं देवतामिव नन्दने ततो बहुविधां चिन्तां चिन्तयामास वानरः यां कपीनां सहस्राणि सुबहून्ययुतानि च दिक्षु सर्वासु मार्गन्ते सेयमासादिता मया चारेण तु सुयुक्तेन शत्रोः शक्तिमवेक्षता गूढेन चरता तावदवेक्षितमिदं मया राक्षसानां विशेषश्च पुरी चेयं निरीक्षिता राक्षसाधिपतेरस्य प्रभावो रावणस्य च यथा तस्या प्रमेयस्य सर्वसत्पदयावतः समाश्वासयितुं भार्यां पतिदर्शनकाङ्क्षिणीम् अहमाश्वासयाम्येनां पूर्णचन्द्रनिभाननाम् अदृष्टदुःखां दुःखस्य न ह्यन्तमधिगच्छतीम् यदि ह्यहं स्यतीमेनां शोकोपहतचेतनाम् अनाश्वास्य गमिष्यामि दोषवद्गमनं भवेत् गते हि मयि तत्रेयं राजपुत्री यशस्विनी परित्राणमपश्यन्ति जानकी जीवितं त्यजेत् यथा च स महाबाहुः पूर्णचन्द्रनिभाननः समाश्वासयितुं न्यायः सीतादर्शनलालसः निशाचरेणां प्रत्यक्षमक्षमं चाभिभाषितं कथं नु खलु कर्तव्यमिदं कृच्छ्रगतो ह्यहम् अनेन रात्रिशेषेण यदि नाश्वास्यते मया सर्वथा नास्ति सन्देहः परित्यक्ष्यति जीवितम् रामस्तु यदि पृच्छेन्मां किं मां सीता ब्रवीद्वचः किमहं तं प्रति ब्रूयामसम्भाष्य सुमध्यमाम् सीता सन्देशरहितं मामितस्त्वरयागतम् निर्दहेदपि काकुत्स्थः क्रोधतीव्रेण चक्षुषा यदि वोद्योजयिष्यामि भर्तारं रामकारणात् व्यर्थमागमनं तस्य ससैन्यस्य भविष्यति अन्तरं त्वहमासाद्य राक्षसीनामवस्थितः शनैराश्वासयाम्यद्य सन्तापबहुलालिमाम् अहं ह्यतितनुश्चैव वानरश्च विशेषतः वाचं चोदाहरिष्यामि मानुषीमिह संस्कृताम् यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृताम् रावणं मन्यमाना मां सीता भीता भविष्यति अवश्यमेव वक्तव्यं मानुषं वाक्यमर्थवत् मया सान्त्वयितुं शक्या नान्यथेयमनिन्दिता सेयमालोक्य मे रूपं जानकी भाषितं तथा रक्षोभिस्त्रासिता पूर्वं भूयस्त्रासमुपैष्यति ततो जातपरित्रासा शब्देन
चित्तं कुर्यान्मनस्विनी जानाना मां विशालाक्षी रावणं कामरूपिणम् सीतया च कृते शब्दे सहसा राक्षसी गणः नानाप्रहरणो घोरस् समेयादन्तकोपमः ततो मां सम्परिक्षिप्य सर्वतो विकृताननाः वधे च ग्रहणे चैव कुर्युर्यत्नं महाबलाः तं मां शाखाः प्रशाखाश्च स्कन्धांश्चोत्तमशाखिनां दृष्ट्वा च परिधावन्तं भवेयुः परिशङ्किताः मम रूपं च सम्प्रेक्ष्य वने विचरतो महत् राक्षस्यो भयवित्रस्ता भवेयुर्विकृतस्वराः ततः कुर्युः समाह्वानं राक्षस्यो रक्षसामपि राक्षसेन्द्रनियुक्तानां राक्षसेन्द्रनिवेशने तेषु लशरनिस्त्रंश विविधायुधपाणयः आपतेयुर्विमर्देऽस्मिन् वेगेनोद्वेगकारणात् संवृद्धस्तैस्तु परितो विधमे राक्षसं बलम् शक्नुयां न तु सम्प्राप्तुं परं पारं महोदधेः मां वा गृह्णीयुरावृत्य बहवः शीघ्रकारिणः स्यादियं चागृहीतार्था मम च ग्रहणं भवेत् हिंसाभिरुचयो हिंस्यूरिमां वा जनकात्मजां विपन्नं स्यात् ततः कार्यं रामसुग्रीवयोरिदम् उद्देशे नष्टमार्गेऽस्मिन् राक्षसैः परिवारिते सागरेण परिक्षिप्ते गुप्ते वसति जानकी विशस्ते वा गृहीते वा रक्षोभिर्मयि संयुगे नान्यं पश्यामि रामस्य सहायं कार्यसाधने विमृशंश्च न पश्यामि यो हते मयि वानरः शतयोजनविस्तीर्णं लङ्घयेत महोदधिम् कामं हन्तुं समर्थोऽस्मि सहस्राण्यपि रक्षसां न तु शक्याम्यहं प्राप्तुं परं पारं महोदधेः असत्यानि च युद्धानि संशयो मे न रोचते कश्च निःसंशयं कार्यं कुर्यात् प्राज्ञः ससंशयम् एष दोषो महान् हि स्यान्मम सीताभिभाषणे प्राणत्यागश्च वैदेह्या भवेदनभिभाषणे भूताश्चार्था विरुध्यन्ति देशकालविरोधिताः विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निश्चितापि न शोभते घातयन्ति हि कार्याणि दूतः पण्डितमानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं मम लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् कथं नु खलु वाक्यं मे शृणुयान्नो द्विजेत च इति सञ्चिन्त्य हनुमांश्चकारमतिमान्मतिम् राममक्लिष्टकर्माणं सुबन्धुमनुकीर्तयन् नैनामुद्वेजयिष्यामि तद्बन्धुगतचेतनाम् इक्ष्वाकूणां वरिष्ठस्य रामस्य विदितात्मनः शुभानि धर्मयुक्तानि वचनानि समर्पयन् श्रावयिष्यामि सर्वाणि
मधुरां प्रब्रुवन् गिरं श्रद्धास्यति यथा सीता तथा सर्वं समादधे इति स बहुविधं महाप्रभावः जगतिपतेः प्रमदामवेक्षमाणः मधुरमवितथं जगादवाक्यम् द्रुमविटपान्तरमास्थितो हनूमान् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 30 सर्गः। जानकीकान्तस्मरणं। जय जय राम राम।